ॐकारं कुण्डली स्वयं अत्र ब्रह्मादये सर्वतिष्ठन्ति सततं प्रिये प्रणवत प्राणमयं वर्णं सदा शिवमयं सदा सदा ईश्वर संयुक्तं चतुर्वर्गप्रदायकम् न गति विवद्यते नाथं तमेक शरणं प्रभु। पापपङ्के निमग्नस्मि त्राहि मां मधुसूदन। मोहितो मोहजालेन पुत्रदारा गृहादिषु तृष्णाया पीडयमनु यस्मि त्राहि मां मधुसूदन। भक्तिहीनं सदीनं सदुःखसुखातुरं प्रभु अनाश्रयं सनाथं स त्राहि मां मधुसूदन। गतागतेन सन्तोऽस्मि दीर्घसंसारवन्तसु जेन भयो न गोस्वामी त्राहि मां मधुसूदन। वहयोऽपि मया दृष्टा योनिदार पृथक पृथक गर्भवासे महादुःखं त्राहि मां मधुसूदन। तेन देव प्रपन्नस्मि नारायण परायण जगत संसार मुख्यार्थ त्राहि मां मधुसूदन। भाष्यामि यथोत्पन्नं प्रपन्नामि तवाग्रतः जरामरण भीतोऽस्मि त्राहि मां मधुसूदन। सुकृतं न कृतं किञ्चित् दुष्कृतं सकृतं मया घोर संसार निमग्नस्मि त्राहि मां मधुसूदन। देहान्तरे सनिर्माण भव शक्ति प्रमाणिका असक्तं हीन बीजं स त्राहि मां मधुसूदन। वाक्यानां प्रतिग्रातां कर्मणा नैव तत्कृतं मोहमूर्ह दुरासारं त्राहि मां मधुसूदन। यत्र यत्र जुष्मितासुकेन परिकीर्तनं येन तं पठितं नित्यं पुनर्जन्म न विद्यते। ও হরি ও।